भगवान उवाच मूलमूलं मनश्शाकम् अश्वत्थं प्रावरव्ययम् छन्दांसि यस्य पर्णानि यस्तं वेद स वेदवित् अदश्चोदं च सुतातस्य शाखा पुनः प्रबुद्धा विजय प्रवाला अदश्च मूलानि अनुसन्ततानि कर्मानुबन्धीनि मनुष्य लोके ततोपलभ्यते सन्तो न चाचीर्न च संप्रतिष्ठा अश्वत्थमेनां सुविरूढमूलम् असङ्घशशेन तुलेन चित्वा तदा पदं तत्परिमार्गितव्यं यस्मिन् गतानानि वर्णन्ति भूया नमेव चाद्यं पुरुषं प्रपद्ये यथा अप्रवृत्ति पृष्टा पुराणि निर्माणमोहा चित्तसङ्गदोषा अध्यात्मनित्याभिनिवृत्तकामा द्वन्द्वैर्मुक्ता भगदुःख सम्यक् कञ्चित् निमूला पदम् अव्ययं तत् न तद्भासयते सूर्यो न तद्भासयते सूर्यो न शशाङ्को न पावका यत्कत्वा न निवर्तन्ते तद्धाम परमं मम ममेवांशो जीवलोके जीवभूया सनातना मुना शश्राणि इन्द्रियाणि प्रकुल्पितानि कर्षति शरीरं शरीरं यदवाप्नोति यच्चापि उत्क्रामति स्वैत्वैतानि सम्यादि आयुर्गन्धानि वाचया श्रोत्रं चक्षुस्पर्शनं च दर्शनं ज्ञानमेव च अधिष्ठायं मनश्चाय विशामुपसेवते उत्क्रामन्तं स्थितं वापि कुञ्जानं वा गुणान्वितं विमुरानानुपश्यन्ति पश्यन्ति ज्ञानचक्षुषा यतन्तो योगिनश्चैन पश्यन्ति आत्मने अवस्थितं यतन्तो अपि कृतात्मानोनैनं पश्यन्ति अचेतसा हितादित्य कथं ते ज्योतिकर्पाशयते अखिल यच्चन्द्रमसि यच्चाग्नौ तत्ते ज्योतिमामकं कामाविष्टच भूतानि नारयामि अहम् ओजसा पुष्णामि चौहरि सर्वा सोमो भूत्वा स सात्मकः अहं वैश्वानरो भूत्वा प्राणिना देहामाश्रिता नानाप्राणसमायुक्त्य जामि अन्यं चतुर्विधं सर्वस्य च सन्निविष्टो ज्ञानं मत्तः स्मृतिज्ञानम् अपोवनं च वेदस्त सर्वे अहमेव वेद्यो वेदान्तत्वे वेदेय चाहम् द्वाविमो पुरुषो लोके शरच्चाक्षर एव च कक्षरः सर्वाणि भूतानि कूटस्थोक्षर कूटस्थर उच्यते हरिः ओम्।